ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणं सिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तद्धितप्रकरणे भवामः। अस्माकं क्रमे तत्र तद्धितेषु ठञधिकारस्य अवान्तरप्रकरणस्य आर्ह्यप्रकरणम् इत्याख्यस्य तत्र त्रयोदशः पाठः अन्तिमश्च पाठः सम्पन्नः। अस्मिन् त्रयोदशे पाठे तत्र वयं सर्वादौ तावत् तत्र पठितवन्तः सूत्रं शीर्षच्छेदाद्यच्च इति। तत्र नाम शीर्षच्छेद इत्यस्मात् शब्दात् यत् प्रत्ययः ठञ् प्रत्ययः अपि भवति तदर्हति इत्यस्मिन् अर्थे इति तस्य अर्थः दृष्टः। तत्र उदाहरणं शिरश्छेदं नित्यम् अर्हति शिरश्छेद्यः इति। शीर्षश्छेद्यः इति एकम् उदाहरणं, शैर्षश्छेदिकः इति च अपरम् उदाहरणं। प्रकृते तद् यत् अपि च ठञ् इत्यनयोः द्वयोः प्रत्ययोः संनियोगेन शिरस् इति शब्दस्य शीर्ष इति आदेशः अपि निपात्यते। तदेव तत्र उक्तं यट्ठकोः संनियोगेन शिरसः शीर्षभावः निपात्यते इति। तदनन्तरं दण्डादिभ्यः इति सूत्रम् अस्माभिः पठितं। दण्डादिभ्यो यत् इत्येवं रीत्या अस्य सूत्रस्य तत्र पाठभेदाः अपि दृश्यन्ते इत्यपि अस्माभिः तत्र विचारितं। तत्र दण्डादिगणे पठितेभ्यः शब्देभ्यः तदर्हति इत्यस्मिन् अर्थे यत् इति प्रत्ययः भवति। दण्डम् अर्हति इति दण्ड्यः, अर्घम् अर्हति इति अर्घ्यः, वधम् अर्हति इति वध्यः इति एते तत्र प्रयोगाः अस्माभिः लक्षिताः। तदनन्तरं पात्रात् घंश्च इति सूत्रम् अस्माभिः पठितं। तत्र पात्र इति शब्दात् घन् प्रत्ययः यत् प्रत्ययः भवति तदर्हति इत्यस्मिन् अर्थे पात्रीयः पात्र्यः इति रूपद्वयं क्रमशः साधितं। ततः परं कडङ्गरदक्षिणाच्छ च इति तत्र सूत्रम् अस्माभिः पठितं। तत्र कडङ्कर अपि च दक्षिणा इति आभ्यां शब्दाभ्यां यत् प्रत्ययः भवति, छ प्रत्ययः भवति, चकारात् यत् प्रत्ययः अपि स्वीक्रियते। कडङ्करोति इति विग्रहे अतः एव निपातनात् खच् नाम कडङ्कर इति शब्दे खच् प्रत्ययः तस्य मुमागमश्च तत्र निपातनादेव सिद्ध्यति इति च अस्माभिः तत्र पठितम्। उदाहरणद्वयं तत्र साधितं। कडङ्करं माषं मुद्गादिकाष्ठम् अर्हति इति कडङ्करीयो गौः नाम माष मुद्गादिकाष्ठं कडङ्करं भवति इति तस्य अर्थः उदाहरणकथनवेलायां ग्रन्थकारेण उक्तः। तथैव तत्र कडङ्कर्यः इति उदाहरणान्तरं च अस्माभिः दृष्टम्। ततः दक्षिणाम् अर्हति इति दक्षिणीयः इति एकं रूपं, दक्षिण्यः इति च अपरं रूपम् अस्माभिः साधितं। तदनन्तरं सूत्रं पठितं स्थालीबिलात् इति। स्थालीबिल इत्यस्मात् शब्दात् तदर्हति इत्यस्मिन् अर्थे तत्र यत् प्रत्ययः भवति इति तस्य अर्थः। स्थालीबिलम् अर्हन्ति स्थालीबिलीयाः न छ प्रत्ययोपि भवति यत् प्रत्ययोपि भवति। स्थालीबिलीयाः तण्डुलाः, स्थालीबिल्याः च तण्डुलाः नाम स्थालीबिल्याः इति अपरमपि उदाहरणं तत्र साधितम्। अर्थस्तु पाकयोग्याः इत्यर्थः इति तत्र उक्तम्। ततश्च यज्ञऋतुभ्यां घघञौ इति सूत्रं पठितं।
तत्र यज्ञ इति शब्दात् ऋत्विक् इति शब्दात् च ख अपि च खञ् इति एतत् प्रत्ययद्वयं भवति, यथासङ्ख्यम् इदं प्रत्ययद्वयं भवति इति तत्र उक्तं। तत्र यज्ञं ऋत्विजं वा अर्हति इति यज्ञियः यज्ञियः इति एकं रूपं, घप्रत्ययान्तम् अपि च आर्त्वीजीनः इति खञ् प्रत्ययान्तम् अपरं रूपम् आर्त्वीजीनः यजमानः इति रूपं च साधितं। ततश्च यज्ञत्वभ्यां तत्कर्मार्हतीत्युपसङ्ख्यानम् इति तत्र अस्माभिः वार्तिकमेकं पठितम्। तत्कर्म अर्हति इत्यस्मिन् अर्थे यज्ञ इति शब्दात् ऋत्विक् इति शब्दात् च तत्र खयोः उपसङ्ख्यानं कर्तव्यम् इति वार्तिकस्य आशयः तत्र व्याख्यायाम् अस्माभिः विस्तरेण दृष्टः। तत्र क्रमशः उदाहरणद्वयं साधितं, यज्ञो देशः आर्त्वीजीनः ऋत्विक् इति उदाहरणद्वयं तत्र साधितम्। एवञ्च तत्र अन्ते ग्रन्थकारेण उक्तम् इति आर्ह्याणां ठयादीनां द्वादशानां पूर्णः अवधिः इति तत्र उक्तम्। अयञ्च आर्ह्यप्रकरणस्य अन्तिमः पाठः गतपाठः सम्पन्नः। अधुना तावत् तत्र वयम् अग्रिमस्य प्रकरणस्य आरम्भं कुर्वन्तः स्मः। अग्रिमप्रकरणस्य आरम्भं कुर्वन् ग्रन्थकारः कथयति, अथ ठञधिकारे कालाधिकारप्रकरणम् इति। प्रकृते इदानीं कालाधिकारप्रकरणम् आरब्धं भवति। इदम् अपि ठञधिकारप्रकरणस्य तत्र अवान्तरप्रकरणं भवति। यथा आर्ह्यप्रकरणम् अस्माभिः पठितं तद्वत् ठञाधिकारे विद्यमानम् इदमपि प्रकरणान्तरं भवति, कालाधिकारप्रकरणम् इति। एवञ्च ठञधिकारे कालाधिकारप्रकरणस्य अस्य अधुना अस्माकं क्रमे तत्र प्रथमः पाठः आरब्धः भवति। एषः प्रथमः पाठः अस्य प्रकरणस्य भवति। समीचीनम्, अस्तु। एवञ्च किम् अत्र व्याख्याता आदौ कथयन् अस्ति तत् पश्यामः। अथ तद्धितेषु प्राग्वतीयष्ठञ् एवं खलु अस्माभिः तत्र आर्ह्यप्रकरणस्य आरम्भे तत्र प्राग्वतीयष्ठञ् इति न, प्राग्वतेष्ठञ् पञ्चमाध्यायस्य प्रथमपादस्य 18 सूत्रं तत्र अस्माभिः पठितम् आसीत्। नाम ठञधिकारः तेन तुल्यं क्रिया चेद्वतिः इत्यतः पूर्वं भवति इति तत्र अस्माभिः एषः विषयः दृष्टः। आम्, तर्हि तत्र कथयति, अथ तद्धितेषु प्राग्वतीये ठञधिकारे कालाधिकारो निरूप्यते। कालाधिकारः एषः वर्तते, अतः तस्य निरूपणम् अधुना वयं कुर्मः। कथयति, अतः परं ठञेवेति, मूले पश्यन्तु, अतः परं ठञेव नाम इतः, अतः परम्, अतः नाम अस्मात्, अतः इत्यस्य कोऽर्थः अस्मात् अथवा एतस्मात्। अतः परं ठञेव, एतस्मात् परं ठञ् इत्येव भवति इति भावः। सम्यक्। तर्हि अग्रे कथयति, आर्ह्येषु अर्थेषु प्राग्वतीयठञपवादाः आर्ह्याष्ठगादयः। नाम आर्ह्येषु अर्थेषु प्राग्वतीयः यः ठञ् अस्माभिः प्राग्वतेष्ठञ् इत्यनेन यः ठञ् उक्तः तस्य अपवादाः आर्ह्याः ठगादयः तत्र 12 प्रत्ययाः अस्माभिः पठिताः, ठञः अपवादभूताः। सम्यक्। तत्र विकल्पेनापि ठञ् प्रवृत्तः, यत्र प्रत्ययविशेषः न उक्तः तत्र ठञ् अपि प्रवृत्तः, परन्तु एते अस्माभिः पूर्वं पठिताः। सम्यक्। अग्रे कथयति, आर्ह्यार्थेषु निरूपितेषु तत ऊर्ध्वम्, एवं खलु, आर्ह्यार्थेषु निरूपितेषु तत ऊर्ध्वं ठगादिप्रत्ययानाम्, एवं खलु, अनुवृत्तेरसम्भवात् प्राग्वतीयः ठञ् एव अनुवर्तते इत्यर्थः। एवं खलु। नाम
आर्ह्यार्थेषु निरूपितेषु नाम आर्ह्यार्थे ये प्रत्ययाः अस्माभिः 12 प्रत्ययाः पठिताः ते तु निरूपिताः। ते तु तदेव तत्र तदर्हति एतावत्पर्यन्तमेव आसन्, अतः एव ते आर्ह्याः इति उच्यन्ते इति आर्हादगोपुच्छसङ्ख्यापरिमाणाष्टके इत्यत्र अस्माभिः सूक्ष्मतया ज्ञातं सम्यक्। ततोर्ध्वं ठगादिप्रत्ययानाम् अनुवृत्तेरसम्भवात् नाम तदर्हति इत्यतः अग्रे नाम अत्र इतः अग्रे नाम यज्ञनतृभ्यां घघञम् एतावत्पर्यन्तं तदर्हति इत्यस्य विषयः खलु आसीत्। इतः अग्रे तेषाम् अनुवृत्तेरसम्भवात् नाम ठगादयः ये वर्तन्ते ठञः अपवादाः अपवादप्रत्ययाः तेषाम् इदानीम् इतः अग्रे अनुवर्तनं न भवति सम्यक् असम्भवात्। प्राग्वतीयः ठञ् एव अनुवर्तते इत्यर्थः। प्राग्वतीयः ठञ् इति यः प्रत्ययः तस्य एव अनुवर्तनं भवति इति अर्थः वर्तते यद्मूले उक्तं किम् अतः परं ठञ्येव अतः नाम अस्मात् अथवा एतस्मात् परं नाम इदानीं यत् अस्माभिः प्रकरणम् आरभ्यते ततः अग्रे इदानीं केवलः ठञ् एव अनुवर्तते। आम् मध्ये तस्य अपवादः कश्चन भवितुम् अर्हति, परन्तु इतः पूर्वं ठञः अपवादाः ये ठगादयः 12 पठिताः ते तु इतः अग्रे नायास्यन्ति इति भावः। समीचीनम्। एतावद् उक्त्वा ततः परं सूत्रार्थम् आरभते ग्रन्थकारः कथयति पारायणतुरायणचान्द्रायणं वर्तयति इति। सम्यक्। तत्र पारायणतुरायणचान्द्रायणम् इति एकं पदं भवति। पदमिदं द्वितीयाविभक्तेः एकवचनान्तं भवति। वर्तयति वर्तयति इति क्रियापदं भवति। वृतुवर्तने इति धातोः णिजन्तः अयं प्रयोगः अथवा णिजन्तम् इदं क्रियापदं भवति। वर्तयति लटि प्रथमपुरुषस्य एकवचने अणिजन्तः प्रयोगस्तु तत्र वर्तते इति भवति। वर्तते इत्यस्य णिजन्तः प्रयोगः अयं वर्तयति इति। समीचीनं। तत्र पारायणञ्च तुरायणञ्च चान्द्रायणञ्च इति एतेषां समाहारद्वन्द्वः भवति। समाहारद्वन्द्वस्यास्य द्वितीयान्तमिदं भवति। समीचीनं। तत्र प्रकृते किं किम् अनुवर्तते तद् द्रष्टव्यं। व्याख्याता कथयति द्वितीयान्तेभ्यः पारायणादिशब्देभ्यः वर्तयेतीत्यर्थे ठञ् स्यादित्यर्थः। वर्तयति इत्यस्मिन् अर्थे ठञः अनुवर्तनं भवति इति। प्रकृते ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इति एते च अधिकाराः लभ्यन्ते। समीचीनम्। अग्रे कथयति पारायणं वेदाध्ययनम्। उदाहरणं प्रस्तोतव्यं वर्तते, परन्तु ततः पूर्वं तत्र किं नाम पारायणम् इति अस्ति उच्यमानं। तत्र सूत्रार्थस्तु उक्तः एव द्वितीयान्तेभ्यः पारायणादिशब्देभ्यः वर्तयति इत्यर्थे ठञ् स्यात्। पारायणं वर्तते मूले उदाहरणं यदुक्तं खलु पारायणं वर्तयति पारायणिकश्छात्रः उदाहरणं किं साधनीयं पारायणिकः इति उदाहरणं साधनीयं। परन्तु तत्र पारायण इति शब्दस्य अर्थः कः तद् व्याख्यात्रा उच्यमानं वर्तते। वेदाध्ययनं तद्वर्तयति वर्तयति इत्यस्य कोऽर्थः आवर्तयति इत्यर्थः। नाम तस्य आवर्तनं करोति आवृत्तिं करोति। स्वाध्यायार्थं वा स्वाध्यायदृष्ट्या वा अथवा पारायणदृष्ट्या वा वेदाध्ययनदृष्ट्या वा अध्ययनदृष्ट्या वा तस्य पारायणं करोति इति सः इति अर्थः वर्तयति इत्यस्य भवति। णिजन्तः प्रयोगः अस्ति अयम् इति उक्तमेव। पारायणिकश्छात्रः इति तर्हि पारायण इति शब्दात् तदेव औत्सर्गिकः ठञ्
पारायणतुरायणचान्द्रायणं वर्तयति इत्यनेन भवति। अतः पारायण ठञ् इकादेशः पारायण इका पर्जन्यवल्लक्षणप्रवृत्त्या आदिवृद्धिः ततः यस्येति च इत्यनेन अकारलोपः पारायण इक पारायणिक सुप्रत्ययः सस्य ऋत्वे विसर्गे सति पारायणिकः इति रूपं सिद्धं भवति। एवं खलु। ततः अग्रे कथयति गुरौ अध्येतरि नायं प्रत्ययः। नाम यः अध्येता गुरुः भवति, गुरुरपि अध्येता भवितुम् अर्हति खलु। गुरौ अध्येतरि नाम गुरुः यदि अध्येता वर्तते तस्मिन् अर्थे अयं प्रत्ययः न। कुतः? अनभिधानादिति भावः, नाम अनभिधानात् तथा अभिधानं न भवति। छात्रार्थे एव, छात्र एव यदि अत्र अध्येता वर्तते, पारायणस्य कर्ता वर्तते, तर्हि तस्मिन्नेव अर्थे अत्र ठञ् प्रत्ययः भवति, वर्तयति इत्यस्मिन् अर्थे। सम्यक्। अग्रे कथयति तौरायणिको यजमानः इति। तर्हि तत्र तुरायणं वर्तयति इति विग्रहः कर्तव्यः भवति। एवं खलु। तत्र संवत्सरसाध्यानाम् इष्टीनां नाम भवति तुरायणम्। तस्य पालनं यः करोति यजमानः सः तौरायणिकः भवति। तर्हि प्रकृते अपि तुरायण इति शब्दात् औत्सर्गिकः ठञ् भवति। एवं खलु। ततः तदेव इकादेशादिकं सर्वं भवति। तत्र आदिवृद्धिपर्जन्यवल्लक्षणप्रवृत्त्या लोपः तौरायण सुप्रत्ययः सस्य ऋत्वे विसर्गे सति तौरायणः इति रूपं सिद्धं भवति। एवं खलु। यज्ञविशेषः तुरायणं वैशाखपञ्चभ्यां चैत्रस्य वा इति उच्यते। तुरायणं हि व्रतमप्यधृष्यम् अक्रोधः अकरवं त्रिंशोऽब्दाम् इति शब्दकल्पद्रुमे कानिचन उदाहरणानि अपि तत्र प्रदत्तानि वर्तन्ते। तर्हि तत्र तुरायण इत्यस्मात् शब्दात् ठञ् सति तौरायणिकः इति रूपं सिद्धं भवति। कथयति ऋत्विजिनायं प्रत्ययः, नाम ऋत्विजयः भवति, तस्मिन् अर्थे अयं प्रत्ययः नास्ति। ऋत्विज यदि तुरायण आचरणम् अथवा तुरायणं करोति, यज्ञविशेषं करोति, तर्हि तस्मिन् अर्थे नाम ऋत्विजर्थे अत्र अयं प्रत्ययः न भवति, अपि तु यः यजमानः वर्तते तस्य अर्थे एव अयं प्रत्ययः भवति। अत एव तत्र मूले उक्तं तौरायणिकः यजमानः। तुरायणशब्दस्य अर्थः मूले अपि उक्तः, भवन्तः पश्यन्तः सन्ति उदाहरणात् पूर्वं। तुरायणं यज्ञविशेषः तं वर्तयति तौरायणिको यजमानः। सम्यक्। कथयति ऋत्विजिनायं प्रत्ययः, नाम ऋत्विजः अर्थे अयं प्रत्ययः न भवति। कुतः न भवति इति चेत् अनभिधानादिति भावः, नाम अभिधानमेव नास्ति। अभिधानं नास्ति इति कृत्वा अनभिधानात् इत्थं भवति इति। समीचीनं। तदनन्तरं चान्द्रायणिक इत्युच्यते। एवं खलु। तर्हि तत्र विग्रहः कथं क्रियते? तत्र चान्द्रायणं वर्तयति। चान्द्रायणाख्यं चान्द्रायणव्रतम् एकं भवति, प्रायश्चित्तपरं व्रतं भवति, तद् आवर्तयति। चान्द्रायणिकः, सः चान्द्रायणिकः भवति। चान्द्रायण इत्यस्मात् शब्दात् ठञ् अन्यानि कार्याणि भवन्तः जानन्ति। इकादेशः आदिवृद्धिः अलोपः चान्द्रायणिक सुप्रत्ययः सस्य ऋत्वे विसर्गे सति चान्द्रायणिकः इति रूपं सिद्धं भवति। अग्रे कथयति चान्द्रायणं कृच्छ्रविशेषः। कृच्छ्रविशेषः नाम प्रायश्चित्तविशेषः। कृच्छ्रशब्दस्य वस्तुतः कष्टम् इत्यर्थः भवति, प्रायश्चित्त
प्रायश्चित्तार्थे प्रायश्चित्तमपि सरलं न भवति, कष्टं क्षन्तव्यः, कष्टं सोढ्वा एव प्रायश्चित्तमपि कर्तव्यं भवति। अतः तस्मिन् अर्थे एव अत्र कृच्छ्रितिशब्दः प्रयुक्तः इति भाति। व्याख्यात्र अस्तु इति एतावान् विशेषः पारायणतुरायणचान्द्रायणं वर्तयति इति सूत्रे वर्तते। इदानीम् अग्रिमं सूत्रं वयं पश्यामः। अग्रिमं सूत्रं वर्तते एवं: संशयमापन्नः इति। तत्र सूत्रे द्वे पदे स्तः, संशयम् इत्येकम्, आपन्नः इति च अन्यं प्रथमान्तं। संशयम् इति द्वितीयाविभक्तेः एकवचनान्तं रूपं भवति, आपन्नः इति प्रथमान्तं भवति। प्रकृते तदर्हति नैव प्रकृते तदेव ठञ् औत्सर्गिकः ठञ् ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इत्येतेषां पदानाम् अनुवर्तनं भवति। सम्यक् व्याख्याता कथयति। अस्मिन्नर्थे संशयशब्दात् द्वितीयान्तात् ठक् स्यात् इत्यर्थः। कथयति अत्र आपन्नः इति कर्तरिक्तः। आपन्न इत्यस्मिन् शब्दे आङ् उपसर्गपूर्वकात् पदगतौ इति धातोः क्तप्रत्यये सति आपन्न इति रूपं सिद्ध्यति। तत्र पदधातोः यः दकारः क्तप्रत्ययस्य यः तकारः, अनयोः उभयोरपि नकारादेशः भवति, तच्च अग्रे अनुपदमेव ज्ञास्यते। समीचीनम्। इति कर्तरिक्तः, तेन सूत्रेण कर्तरि क्तप्रत्ययः भवति इति। समीचीनम्। ततः अग्रे कथयति विषयतया प्राप्तः इत्यर्थः उपसर्गवशात् इति। नाम संशयम् आपन्नः नाम संशयविषयीभूतः यः भवति सः तस्मिन् अर्थे अत्र संशय इत्यस्मात् द्वितीयान्तात् शब्दात् ठञ् इति औत्सर्गिकः प्रत्ययः भवति इत्यर्थः। अतः एव कथयति, पश्यन्तु अग्रे, संशयविषयभूतोऽर्थ इति। तत्र मूले पश्यन्तु, संशयविषयीभूतः अर्थः, संशयविषयीभूतः अर्थः एवं किल, नाम तदेव संशयस्य विषयं प्राप्तः इति अर्थः। समीचीनम्। अतः तत्र सांशयिकः इति रूपं सिद्धं भवति। संशय इति द्वितीयान्तात् ठञ् भवति, इकादेशः आदिवृद्धिः अलोपः, सांशय इक सांशयिक सुप्रत्ययः सस्यरुत्वे विसर्गे सति सांशयिकः इति रूपं सिद्धं भवति। समीचीनम्। अग्रे कथयति तेन समवायेन संशयाधारे सन्देग्धरी नायं प्रत्ययः इति भावः इति। नाम संशयीभूतः अर्थः इति खलु, नाम संशयभूतः यः विषयः वर्तते तेन सह समवायेन नाम संयोगविशेषेण संशयाधारे सन्देग्धरी नाम संशयस्य यः आधारः भवति, कः, सन्देग्धा नाम यः सन्देहं करोति, तस्मिन् अर्थे अयं प्रत्ययः नास्ति इति भावः इति अर्थः वर्तते। नाम संशयविषयीभूतः अर्थः सांशयिकः भवति इति, परन्तु संशयस्य यः कर्ता वर्तते सः सांशयिकः न भवति इति उच्यते। नाम संशयाधारभूतः यः सन्देहस्य कर्ता सन्देग्धा सः तत्र सांशयिकः न भवति इति भावः। समीचीनम्। अस्तु, अमरस्तु अग्रे व्याख्याता कथयति अमरस्तु सांशयिकः संशयमापन्नमानसः इत्याह। अमरकोशकारस्तु कथयति सांशयिकः नाम संशयम् आपन्नमानसः, संशयं प्रति आपन्नं वर्तते मानसं यस्य, सः संशय
सांशयिकः भवति इत्यर्थः। पुनरपि संशयं प्राप्तवत् वर्तते, तस्य मानसं सन्देग्धुः मानसम्, अतः कृत्वा संशयमापन्नः सांशयिकः भवति, संशयमापन्नमानसः सांशयिकः भवति इति। साक्षात् यः संशयस्य कर्ता सः सांशयिकः न भवति इति अत्र प्रतिपाद्यमानं वर्तते इति भावः। समीचीनम्। इति एतावान् विशेषः संशयमापन्नः इति सूत्रगतः भवति। अधुना वयम् अग्रिमं सूत्रं पठामः। अग्रिमं सूत्रं वर्तते योजनं गच्छति इति। तत्र योजनम् इति द्वितीयान्तं भवति। योजन इति शब्दस्य द्वितीयाविभक्तेः एकवचनान्तम् इदं पदं भवति। गच्छति इति तु क्रियापदं भवति। गम् इति धातोः तत्र लटि प्रथमपुरुषस्य एकवचने इदं क्रियापदं भवति। समीचीनम्। अत्र तत्र तन्नाम औत्सर्गिकः ठञ्, ततश्च ज्ञाप्रातिपदिकात् प्रत्ययः, परश्च समर्थानां प्रथमाद्वा एते अधिकाराः लभ्यन्ते। ततः सूत्रार्थं पश्यन्तु। व्याख्याता कथयति द्वितीयान्तात् योजनशब्दात् गच्छतीत्यर्थे ठञ् स्यादित्यर्थः। समीचीनम्। योजनशब्दः द्वितीयान्तः अपेक्षितः, तस्मात् द्वितीयान्तात् गच्छति इत्यस्मिन् अर्थे योजनं गच्छति इत्यस्मिन् अर्थे ठञ् प्रत्ययः भवति, औत्सर्गिकः। समीचीनम्। योजनं गच्छति इति यौजनिकः। सम्यक्। योजन इति द्वितीयान्तात् ठञ् सति इकादेशे आदिवृद्धौ अलोपे च सति यौजन इक यौजनिक सुप्रत्ययः सस्य ऋत्वे विसर्गे सति यौजनिकः इति रूपं सिद्धं भवति। सम्यक्। ततः वार्तिकम् अत्र वर्तते। तच्च एवं क्रोशशतयोजन, पुनः वदामि, क्रोशशतयोजनशतयोरुपसङ्ख्यानम् इति। वार्तिकस्य पदच्छेदः द्रष्टव्यः। क्रोशशतयोजनशतयोः, एवं खलु, उपसङ्ख्यानं। तत्र क्रोशशतयोजनशतयोः इति एकं पदं प्रकृते भवति। क्रोशशत अपि च योजनशत, क्रोशशतयोजनशत इति शब्दद्वयमत्र विवक्षितं। क्रोशशतं च योजनशतं च, क्रोशशतयोजनशते, एवं खलु। तयोः क्रोशशतयोजनशतयोः उपसङ्ख्यानम् इति प्रथमान्तं भवति, एवं किल। ततः इति आभ्यां शब्दाभ्यामपि गच्छति इत्यस्मिन् अर्थे, कीदृशाभ्यां, द्वितीयान्ताभ्यां गच्छति इत्यस्मिन् अर्थे औत्सर्गिकः ठञ् प्रत्ययः भवति इति अस्य वार्तिकस्य अर्थः भवति। तदेव व्याख्याता कथयन् अस्ति। आभ्यामपि नाम क्रोशशत इति शब्दात्, अपि च योजनशत इति शब्दात् अपि, आभ्यामपि द्वितीयान्ताभ्यां गच्छति इत्यर्थे ठञः उपसङ्ख्यानम् इत्यर्थः। समीचीनम्। अग्रे कथयति कोशशतादिति कोशशतादिति मूले पश्यन्तु। क्रोशशतं गच्छति क्रौशशतिकः, एवं खलु। व्याख्यात्रा कोशशतात् इत्यतः तु अग्रिमवार्तिकस्य विषयः उच्यमानः वर्तते। अधुना वयम् अस्य यत् प्रथमं वार्तिकमत्र वर्तते तस्य उदाहरणद्वयं साधयामः। कथं क्रोशशतं गच्छति, क्रोशशतिकः, क्रोशानां शतं क्रोशशतं, तावत्पर्यन्तं यः गच्छति सः क्रोशशतिकः भवति। क्रोशशतशब्दात् ठञ् प्रत्ययः क्रौशशतिक इति रूपं सिद्धं भवति। तदनन्तरं योजनशतं गच्छति इति यौजनशतिकः। तत्र योजनशत् इत्यस्मात् शब्दात् ठञ् सति यौजनशतिकः इति रूपं सिद्धं भवति।
समीचीनम् इति एतावदुक्त्वा ततः परं तत्र अग्रिमं वार्तिकम् अत्र उच्यते। अग्रिमं च वार्तिकं भवति एवं। क्रोशशतादभिगमनम् अर्हतीति क्रौशशतिको भिक्षुः। नैव वार्तिकं तु एवमस्ति। ततोऽभिगमनम् अर्हतीति च वक्तव्यम् इति अग्रिमं वार्तिकम्। अत्र पदच्छेदः ज्ञातव्यः। अत्र ततः इति अव्ययपदं भवति, अभिगमनम् इति प्रथमान्तं पदं भवति, अर्हति इति क्रियापदं भवति, इति अव्ययपदं भवति, च इति अव्ययपदं भवति, वक्तव्यम् इति च तत्र अव्ययपदं भवति, नैव प्रथमान्तं पदं भवति। सम्यक्। तत्र कथयति क्रोशशतात् ल्यब्लोपे पञ्चमी ततोऽभिगमनं न उदाहरणस्य विषये कथयन् अस्ति, वार्तिकस्य विषये नोक्तवान् एषः। वार्तिकस्य तु अर्थः अस्माभिः कर्तव्यः वर्तते। ततः अभिगमनम् अर्हति एवं खलु। ततः इति पञ्चम्यन्तस्य द्योतकं भवति अव्ययम्। अभिगमनम् अर्हति नाम गन्तुं योग्यः भवति इत्यस्मिन् अर्थे। तदेव पञ्चम्यन्तात् शब्दात्, कस्मात् क्रोशशति इति शब्दात्, अपि च क्रोशशत इति शब्दात् योजनशत इति च शब्दात् ठञ् इति प्रत्ययः भवति इत्यर्थः। सम्यक्। तत्र क्रोशशतात् अभिगमनम् अर्हति इति क्रौशशतिकः भिक्षुः इत्युच्यते इति प्रथमम् उदाहरणम् उच्यते। तत्र ल्यब्लोपे पञ्चमी इति कथयन् अस्ति, नाम क्रोशशतम् अतीत्य अभिगमनम् अर्हति। ल्यब्लोपपञ्चमी च अस्माभिः तत्र विभक्त्यर्थप्रकरणे पठिता। प्रासादात् प्रेक्षते अर्थात् प्रासादम् आरुह्य प्रेक्षते इत्यर्थः। तद्वत् प्रकृतेपि क्रोशशतात् नाम उदाहरणस्य विग्रहे पश्यन्तु, क्रोशशतात् अभिगमनम् अर्हति नाम क्रोशशतम् अतीत्य अभिगमनम् अर्हति इति अर्थः। तत्र अभिगमनं नाम तदेव सामीप्यं, समीपे गन्तुं योग्यः इति, नाम समीपगमनम् इति। समीचीनं। तर्हि कोऽर्थः नाम क्रोशशतम् अतीत्य अभिगमनम् अर्हति नाम क्रोशशतात् अभिगमनम् अर्हति इति खलु उक्तम्। अस्य अर्थः कः? अर्थात् क्रोशशतं यावत् दूरं गत्वापि अभिगमनम् एव अर्हति। दूरे बहु दूरं न गच्छति, पुनः क्रोशतं गत्वा पुनः आगच्छति इति अर्थः अत्र ज्ञेयः। एवं किल। तत्र कथयति मूले तु व्याख्यात्रा तु एतावदेव उक्तम्। इदानीम् उदाहरणं क्रौशशतिको भिक्षुः इति खलु। तर्हि क्रोशशति इति शब्दात् ततः अभिगमनम् अर्हति इति वक्तव्यं। नाम अस्मिन् अर्थे क्रोशशत इति पञ्चम्यन्तात् शब्दात् ठञ् प्रत्ययः कर्तव्यः। उदाहरणं समानं, क्रौशशतिकः। एवमेव योजनशतिक आचार्यः, अस्य विग्रहः अपि कथं पञ्चम्यन्ततया अस्य विग्रहः भविष्यति कथं, योजनशतिक
शतात् अभिगमनम् अर्हति एवं रीत्या यौजनशतिकः आचार्यः इति। एवं किल। इति च अस्य अर्थः। इदं च उदाहरणम् अस्माभिः एवं रीत्या द्रष्टव्यं, साधनीयम्। अस्य च अत्र अर्थः अवगन्तव्यः। नाम योजनशतं दूरे स्थित्वा अपि तत्र अभिगमनम् एव अर्हति। नाम सामीप्येन एव गन्तुं योग्यः यः भवति आचार्यः, सोऽयम् आचार्यः यौजनशतिकः आचार्यः इति तस्य अर्थः अवगन्तव्यः। अर्थे साम्यं भवति। यतः अस्माभिः गत उदाहरणस्य क्रौशशतिकः इत्यस्य यथा उदाहरणं चर्चितम्, उदाहरणस्य व्याख्या यथा चर्चिता तद्वत् प्रकृते अपि एवं खलु। ततः अग्रे किं कथयन्नस्ति व्याख्याता इति पश्यामः। आम्, एषः इदानीम् अग्रिमं सूत्रं प्रविशति। सत्यं, मूले अपि अग्रिमसूत्रस्य एव विचारः तत्र क्रियमाणः वर्तते। अग्रिमं च सूत्रं भवति एवं पथः ष्कन् इति। तत्र पथः इति पञ्चम्यन्तं पदं भवति। एवं किल। कस्य शब्दस्य? पथिन् इति शब्दस्य। ष्कन् इति तु प्रथमान्तं भवति। एवं किल। प्रकृते तत्र औत्सर्गिकः ठञ् प्रातिपदिकात् ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इति च अनुवर्तते। सम्यक्। ततः तस्य अर्थः उच्यते। पश्यन्तु, द्वितीयान्तात् पथिन् शब्दात् गच्छतीत्यर्थे कन् स्यादित्यर्थः इति। तर्हि द्वितीयान्तात् इति अर्थः कुतः आगतः इति जिज्ञासा खलु जायते। इति चेत् तदेव गतप्रकरणस्य तदर्हति इति सूत्रं यत् पठितं खलु, तस्मात् तत् इत्यस्य अनुवर्तनम् आगच्छति। पारायणतुरायणम् इत्यत्रापि, संशयमापन्नः इत्यत्रापि, योजनं गच्छति इत्यत्रापि। एवं खलु। अतः प्रकृतेऽपि तदर्हति इत्यस्मात् तद् इत्यस्य अनुवर्तनं ग्राह्यम्। अत एव एतादृशः अर्थः आगच्छति खलु। अन्यथा पथः इति पञ्चम्यन्तं वर्तते खलु अत्र, वा न वा? द्वितीयान्तात् पथिन् शब्दात् गच्छति इत्यर्थे ष्कन् स्यात् इत्यर्थः। तर्हि पन्थानं गच्छति इति पथिकः, पन्थानं गच्छति इति पथिकी च रूपद्वयं भवति। तर्हि तद् पथिन् इत्यस्मात् शब्दात् ष्कन् प्रत्ययः भवति, तस्य क अवशिष्यते। नस्तद्धिते इत्यनेन सूत्रेण पथिन् इत्यत्र विद्यमानस्य नैव नस्तद्धिते इत्यस्य प्रवृत्तिः नास्ति। यतः भसंज्ञा नास्ति खलु। नान्तस्य भस्य टेर्लोपः उच्यते खलु। अत्र भसंज्ञा तु नास्ति। अतः पथिन् इत्यस्मात् ष्कनः क अवशिष्यते। पथिन् क न लोपः प्रातिपदिकान्तस्य इत्यनेन पथिन् इत्यस्य नकारस्य लोपः भवति, तावदेव। सम्यक्। अतः पथि का, पथिका सुप्रत्ययः सस्य ऋत्वविसर्गे सति पथिकः इति रूपं सिद्धं भवति। स्त्रीत्वपक्षे तु षित्वात् ङीष् भवति। अतः पथिक ई ककारोत्तरवर्तिनः अकारस्य लोपः भवति, पथिकी इति रूपं च सिद्धं भवति। समीचीनम्। ततः अग्रिमं सूत्रम् अत्र आरभ्यते। अस्मिन् सूत्रे तावानेव विशेषः आसीत्। अग्रे सूत्रं वर्तते पन्थोणनित्यम् इति। तत्र पन्थः इति प्रथमान्तं पदं भवति।
प्रथमाविभक्तेः एकवचनान्तं भवति। ण इति लुप्तप्रथमाकं भवति। नित्यम् इति नपुंसकलिङ्गे प्रथमाविभक्तेः एकवचनान्तं भवति। अथवा क्रियाविशेषणत्वं चेत् तर्हि तु क्रियाविशेषणत्वानां द्विवचनान्तता ग्राह्या भवति। दीक्षितमते, नागेशमते प्रथमान्तता। तत्र तदर्हति इत्यस्मात् तदित्यनुवर्तते। औत्सर्गिकः ठञ् ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इति अनुवर्तते। व्याख्याता च कथयति अनुवृत्तिविषये पथ इत्यनुवर्तते। गच्छतीति च पथः इत्यस्य अनुवर्तनं वर्तते। तत्र पथष्कन् इत्यतः पथः इत्यस्यापि अनुवर्तनं वर्तते। गच्छति, योजनं गच्छति इत्यस्मात् गच्छति इत्यस्यापि अनुवर्तनं भवति। तत्तु पथष्कन् इत्यत्रापि आसीत् गच्छति इत्यस्य अनुवर्तनं। समीचीनं। कथयति नित्यमिति गच्छति इत्यत्र अन्वितं प्रत्ययार्थप्रविष्टमेव। नाम नित्यमिति पदं यद् वर्तते तद् गच्छति इत्यत्र अन्वयं भजते। अपि च प्रत्ययार्थप्रविष्टमेव, नाम प्रत्ययस्य यः अर्थः वर्तते तस्मिन् प्रविशति इति नित्यार्थः इति भावः। विशेषस्तु उदाहरणे स्फुटीभविष्यति। अग्रे गच्छति न तु विधौ विधानान्वितं, न तु विधौ अन्वितम् इति वा वक्तव्यम्, एवं खलु। अन्वितं सत् महाविभाषानिवृत्त्यर्थं विधावन्वितम् इति वा वक्तव्यं, न तु विधौ अन्वितं। विधानान्वितम् इत्यस्य कः अभिप्रायः? विधौ अनान्वितम् इत्यपि इति विवक्षा स्यात् वा? विधौ अनान्वितम्, अन्वितम् इति न स्यात्, तर्हि आन्वितम् इति स्यात्। न आन्वितम् अनान्वितं, परन्तु तावद् वक्तुं का वा अपेक्षा? विधावन्वितम् इति वा वक्तव्यम् इति मम भाति। अथवा पाठभेदः अपि अत्र द्रष्टव्यः। समीचीनं। कथयति न तु विधावन्वितं सत् महाविभाषानिवृत्त्यर्थम् इति। नित्यमिति महाविभाषानिवृत्त्यर्थं नास्ति, परन्तु प्रत्ययार्थप्रविष्टमेव वर्तते इति। अर्थात् नित्यं पन्थानं गच्छति इति अर्थः। तदेव, अत एव सूत्रार्थे तत्र एवं रीत्या अर्थः लप्स्यते। न तु पन्थानं गच्छति इत्यस्मिन् अर्थे नित्यं णप्रत्ययः इति न, इति भावः। नित्यं पन्थानं गच्छति इति भावः। तदेव सूत्रार्थं यदा भवन्तः श्रोष्यन्ति, पठिष्यन्ति वा, तदा पूर्णतया स्पष्टता भविष्यति। किं कथयति पश्यन्तु। द्वितीयान्तात् पथिन् शब्दात् नित्यं गच्छति इत्यर्थे णप्रत्ययः स्यात्। समीचीनम्। पथिन् शब्दात् नित्यं गच्छति इत्यस्मिन् अर्थे णप्रत्ययः भवति। प्रकृतेः पन्थादेशश्च इत्यर्थः। पथिन् इति प्रकृतिः या, तस्याः स्थाने पन्थ इति आदेशश्च भवति इत्यभिप्रायः। समीचीनम्। कथयति भाष्ये तु नित्यग्रहणं प्रत्याख्यातं। नित्यग्रहणं यद् वर्तते तस्य प्रत्याख्यानं कृतं वर्तते। सम्यक्। अस्तु, तर्हि प्रयोगः साधनीयः। मूले पश्यन्तु, पन्थानं नित्यं गच्छति। न तु अत्र नित्यतया णप्रत्ययः भवति इति नार्थः। पन्थानं नित्यं गच्छति इत्यस्मिन् अर्थे पथिन् शब्दात् णप्रत्ययः पथिन् इत्यस्य स्थाने पन्थ इति च आदेशः। पन्थ ण इत्यस्य अवशिष्यते खलु। आदिवृद्धिः पान्थ अलोपः यस्य इति चैत्यनेन। पान्थ पान्थ सुप्रत्ययः सस्य रुक्तविसर्गे सति पान्थः इति रूपं तत्र सिद्धं भवति। स्त्रीलिङ्गे तु पान्थः इति प्रयोगः उक्तः वर्तते। एवं किल। तर्हि ताच्छीलिके णेपि इति कुतः नोच्यते? परन्तु ताच्छीलिके णेपि
इति आं तथाच्छीलार्थः नास्ति खलु अत्र सत्यं सत्यं अतः णेऽपि अणकृतानि भवन्ति इति अत्र न प्रवर्तते अत्र डावेव भवति इति भावः पान्था इत्युच्यते इति अयं विशेषः अस्मिन् सूत्रे भवति। अग्रे सूत्रं वर्तते उत्तरपथेन हृतं च इति। सूत्रे द्वे पदे त्रीणि पदानि सन्ति इति चिन्तयामि। उत्तरपथेन तृतीयान्तमिदं पदं भवति। उत्तरपथेन आहृतं च एवं खलु उत्तरपथेनाहृतम् आहृतमिति प्रथमान्तं च इति अव्ययपदं भवति। तत्र एवं विभक्तिनिर्देशः उक्तः। प्रकृते योजनं गच्छति इत्यस्मात् सूत्रात् गच्छति इत्यस्य अनुवर्तनं भवति। तत्र प्राग्वतेष्ठञ् इति औत्सर्गिकः ठञ् अनुवर्तते। ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा एते च अधिकाराः अत्र लभ्यन्ते। सम्यक् कथयति। उत्तरपथशब्दात् द्वितीयान्तात् आहृतम् इत्यस्मिन् अर्थे आहृतमित्यर्थे एवं किल आहृतं नाम आनीतम् उदाहरणेषु अर्थः इतोपि स्फुटः भविष्यति। आहृतम् इत्यस्मिन् अर्थे गच्छति इत्यर्थे च गच्छति इत्यपि अनुवर्तते खलु च ग्रहणसामर्थ्यात् गच्छति इत्यर्थे च ठिङ् स्यादित्यर्थः ठिङ् प्रत्ययः भवति इति अर्थो भवति। उदाहरणं पश्यन्तु मूले उत्तरपथेनाहृतम् औत्तरपथिकम् इति एवं खलु उत्तरश्चासौ पन्थाश्च उत्तरपथः तर्हि उत्तरपथेन आहृतं नाम उत्तरपथेन आनीतं यद्वर्तते एवं किल उत्तरपथ इति तृतीयान्तात् प्रकृते यतः उत्तरपथेन इति तत्र तृतीयान्तं पदं वर्तते अतः तन्निर्दिष्टत्वात् तृतीयान्तादेव अत्र प्रकृते प्रत्ययः भवति इति अवगन्तव्यम्। उत्तरपथ ठञ् इकादेशः आदिवृद्धिः औत्तरपथ इक यस्य चैत्यनेन अकारलोपः औत्तरपथ इक औत्तरपथिका सु अं पूर्वरूपं च विधाय औत्तरपथिकम् इति रूपं प्राप्नुमः। उत्तरपथेन गच्छति औत्तरपथिकः अस्मिन्नपि अर्थे समानमेव रूपम् उत्तरपथेन गच्छति इति सूत्रस्य च उदाहरणयोः विशेषः अत्र वार्तिकमुच्यते। वार्तिककृतसूत्रे इतोपि किञ्चित् योज्यमानं वर्तते। किं कथयति तत् पश्यन्तु। आहृतप्रकरणे वारिजङ्गलस्थलकान्तारपूर्वादुपसङ्ख्यानम् इत्युच्यते। आहृतप्रकरणे नाम आहृतस्य प्रकरणे नाम आहृत अर्थस्य यत् प्रकरणं वर्तते नाम अत्र सन्दर्भः यः वर्तते उत्तरपथेन आहृतं च तत्र आहृतं नाम आनीतम् इत्यस्मिन् अर्थे इत्यस्य प्रकरणे वारिजङ्गलस्थलकान्तारपूर्वात् पञ्चम्यन्तं पदं भवति। वारि च जङ्गलं च स्थलं च कान्तारं च कान्तारम् अथवा कान्ताराणि कान्तारम् इति वक्तुं शक्यते। वारिजङ्गलस्थलकान्तारं पूर्वं यस्मात् तत् वारिजङ्गलस्थलकान्तारपूर्वं तस्मात् वारिजङ्गलस्थलकान्तारपूर्वात् प्रकृते।
समाहारद्वन्द्वगर्भबहुव्रीहिः अथवा इतरेतरयोगद्वन्द्वगर्भबहुव्रीहिरपि वक्तुं शक्यते। उपसङ्ख्यानं प्रथमान्तं भवति, नाम इत्येवं रीत्या वचनं कर्तव्यम् इत्यर्थः। कोऽर्थः वार्तिकस्य? व्याख्याता कथयन्नस्ति, पश्यन्तु। वारि जङ्गल स्थल कान्तार एतत्पूर्वात्, नाम एतेषु क्रमशः यदि पूर्वं भवन्ति, कस्मात्? पथिन् शब्दात्, नाम पथिन् शब्दः यदि एतत् पूर्वः भवति तदा तादृशपथिन् इत्यस्मात् शब्दात् तृतीयान्तात् आहृतम् इति गच्छति इत्यर्थे ठञ् भवति इत्यर्थः। ठञ् इत्यर्थः, नाम ठञ् प्रत्ययः भवति इत्यर्थः। नाम तदेव सूत्रे यद् अर्थद्वयं चर्चितं तद् अर्थद्वयम् अत्रापि उच्यमानं वर्तते इत्यर्थः। समीचीनम्। अग्रे कथयति। वारिपथिकम् इति उदाहरणं ददाति। एकमेव उदाहरणं ददाति, अन्यानि उदाहरणानि तु अस्माभिः स्वयमेव अवगन्तव्यानि। सम्यक् कथयति। वारिपथेन गच्छति आहृतं वेत्यर्थः। तर्हि वारिपथशब्दात् ठञ्, वारिपथिक सुप्रत्ययः सस्य ऋत्वे विसर्गे सति वारिपथिकः इति सिद्ध्यति। जङ्गलपथेन आहृतं, जङ्गलपथेन गच्छति आहृतं वा इत्यस्मिन् अर्थे जङ्गलपथशब्दात् ठञ् प्रत्ययः जाङ्गलपथिकः इति द्वितीयम् उदाहरणमत्र सिद्धं भवति। एवं खलु, जङ्गलं नाम वनम्, एवं किल। अतः तदुदाहरणमत्र अवगन्तव्यम्। ततः वारिपथिकम् इति तु वारिपथिकम् इति उदाहरणं तु एकमेव मूले दत्तमस्ति, तत्तु अस्माभिः साधितमेव, नाम जलमार्गः इत्युच्यते। ततश्च जाङ्गलपथेन आनीतं जाङ्गलपथिकः, स्थलपथेन आनीतम् अथवा स्थलपथेन गच्छति अथवा आहृतम् इत्यस्मिन् अर्थे ठञ् सति स्थालपथिकः पथिकः। यतः प्रकृते आदिवृद्धिः भवति, स्थालपथिक इति रूपं सिद्धं भवति। एवमेव कान्तारपथेन गच्छति अथवा आहृतम् एवं किल इत्यर्थे कान्तारपथिकः इति रूपं सिद्धं भवति। आहृतं चेत् कान्तारपथिकं, गच्छति यदि कश्चन तर्हि सः कान्तारपथिकः इति उदाहरणं भवति। सर्वत्र तत्र ठञ् प्रत्ययः भवति, सर्वत्र पथिन् शब्दः अन्ते वर्तते। पूर्वं तु वार्तिके परिगणिताः शब्दाः दृश्यन्ते एव। समीचीनम् इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। कान्तारशब्दस्य अर्थोऽपि वनम् एव, जङ्गलम् इति भवति। समीचीनम्। ततः वयम् इदानीम् अग्रिमं सूत्रं पठामः। अग्रिमं सूत्रं वर्तते एवं। कालात्, यदर्थं मुख्यतया सूत्रमिदं प्रकरणमिदं पठ्यमानं वर्तते, यस्य नाम कालाधिकारप्रकरणम् इति वर्तते। अतः प्रकृते काल इति शब्दात् नैव अयम् अधिकारः वर्तते। कथयति कालात् इति पञ्चम्यन्तं वर्तते इति। सम्यक् कथयति। तत्र मूले पश्यन्तु, व्याख्याता इङ्गितं कुर्वन्नस्ति। इत्यतः प्रागिति व्याख्यानादिति भावः। मूले किमुक्तं तत् पश्यन्तु। व्युष्टादिभ्यो इत्यतः प्राग् अधिकारोऽयम् इति पञ्चमाध्यायस्य प्रथमपादस्य 97तमम् इदं सूत्रं भवति। किं? व्युष्टादिभ्योऽण् इति। ततः पूर्वम् इदं च सूत्रं तत्र 78तमं सूत्रं वर्तते। 97तमं सूत्रं तत्र व्युष्टादिभ्योऽण् इति वर्तते। अतः ततः पूर्वं कालात् इत्यस्य अधिकारः वर्तते इति भावः। समीचीनम्।
अग्रे उच्यते। तेन निर्वृत्तम् इति सूत्रं वर्तते। एतादृशं सूत्रं यद्यपि पूर्वमपि पठितं, परन्तु किञ्चित् अर्थभेदः अस्ति। अत्र कालार्थकः शब्दः एव गृहीष्यते विग्रहे। भवन्तः पठिष्यन्ति, ज्ञास्यते उदाहरणेषु। तेन इति प्रथमान्तं नैव तृतीयान्तं भवति तच्छब्दस्य, तदिति दकारान्तस्य तृतीयाविभक्तेः एकवचनान्तमिदं भवति। निर्वृत्तम् इति प्रथमान्तं भवति। प्रकृते कालात् इति अनुवर्तते, ठञ् इति औत्सर्गिकः ठञ् अनुवर्तते, प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमाद्वा इति एतानि च सूत्राणि अत्र लभ्यन्ते। सम्यक्। ततः सूत्रार्थं पश्यन्तु। व्याख्यात्र सूत्रार्थः उच्यमानः वर्तते। तृतीयान्तान् निवृत्तिमित्यर्थे ठञ् स्यादित्यर्थः। तृतीयान्तात् निवृत्तम् इत्यस्मिन् अर्थे ठञ् इति प्रत्ययः भवति। समीचीनम्। तत्र उदाह्रियते। अह्ना निर्मितम् आह्निकम् एवं रीत्या महाभाष्ये तत्र प्रकरणानाम् आह्निकनाम्ना विभागः दृश्यते किल। प्रथमम् आह्निकं, द्वितीयम् आह्निकं, पस्पशाह्निकं। तद् सः आह्निकशब्दः एवं सिद्ध्यति। तर्हि कथं विग्रहः? अह्ना निर्मितम्, अह्ना निर्वृत्तम् आह्निकं। सम्यक्। निर्वृत्तार्थश्च अस्माभिः तत्र चातुरर्थिकप्रकरणे सुष्ठु निरूपितः, ज्ञातः, पठितो वा। तर्हि अहन् इति शब्दः भवति, तस्मात् ठञ् प्रत्ययः। कालवाचकः शब्दः एव अपेक्षितः। अहन् इति कालवाचकः शब्दः भवत्येव खलु। अतः प्रकृते अहन् इति तृतीयान्तात् ठञ्, तस्य इकादेशः अहन् इका। सम्यक्। अहन् इक इत्यवस्थायाम् अल्लोपोनः इत्यनेन सूत्रेण अहन् इत्यस्य यः अन् वर्तते, तस्य यः अकारः वर्तते उपधाभूतः, तस्य लोपः भवति। अह्न् इका आदिवृद्धिः। ठञ् ङित् इति कृत्वा आदिवृद्धौ आह्न् इक, आह्न् इक, आह्निका इति रूपं सिद्धं भवति। तस्मात् सुप्रत्ययः, तस्य अमादेशः पूर्वरूपे च सति आह्निकम् इति रूपं सिद्ध्यति इति अर्थः। समीचीनम्। ततः कथयति, व्याख्यातः कथयन् अस्ति। किं कथयति पश्यन्तु। अह्नष्टखोरेव इति नियमान्नटिलोपः इति। एवं किल। इदं सूत्रम् अस्माभिः पूर्वं पठितं खलु। समासेषु इदं सूत्रं पठितम्। अह्नः नाम तत्र अहन् इत्येतस्य टखोः एव परतः टिलोपः भवति इत्युच्यते। प्रकृते तु टक् प्रत्ययः नास्ति, न च खप् प्रत्ययः वर्तते। प्रकृते तु ठिङ् प्रत्ययः वर्तते। अतः टिलोपप्रसङ्गः अत्र नास्ति। अतः अल्लोपोनः इत्यनेन सूत्रेण प्रकृते तत्र केवलः अन् इति यः वर्तते अन्ते भागः, तस्य तत्र अकारस्य लोपः वक्तव्यः उपधाभूतस्य। आह्निक सु अं पूर्वरूपम् आह्निकम् इति रूपं सिद्धं भवति। एवमेव तत्र कालवाचकः शब्दः अन्योपि अस्माभिः यदि स्वीक्रियेत, तस्मात् तेन निर्वृत्तम् इत्यस्मिन् अर्थे तत्र औत्सर्गिकः ठञ् प्रत्ययः कर्तुं शक्यते। अन्यानि अपि रूपाणि अत्र साधयितुं शक्यन्ते। यथा मासेन निर्वृत्तं मासिकं, संवत्सरेण निर्वृत्तं सांवत्सरिकं, सप्ताहेन निर्वृत्तं साप्ताहिकं, पक्षेण निर्वृत्तं पाक्षिकं, एवं खलु। इति एतावान् विशेषः एतत् सूत्रगतः भवति। अत्रैव वयम् अद्यतनपाठम् उपसंहरामः। मङ्गलं कुर्मः।
मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु ठञधिकारे कालाधिकारप्रकरणस्यास्य प्रथमः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।